श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। उच्छिष्टगणेशकवचम्। देव्युवाच। देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक बिना ध्यानं बिना मन्त्रं बिना होमं बिना जपम् येन स्मरणमात्रेण लभ्यते चासुचिन्तितम् तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो। ईश्वर उवाच। शृणु देवी प्रवक्ष्यामि गुह्यात् गुह्यतरं महत् उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासेर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जनेरण्ये गह्वरे चरणाङ्गणे सिन्धुतीरे च गङ्गाया कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यक् जपं चरेत् स्नानशौचादिकं नास्ति नास्ति निर्बधनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रदे निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय सखाय च वञ्चकाय वरघ्नाय ब्रह्मणि गमनाय च असक्ताय च क्रूराय गुरुद्रोहरताय च न दातव्यं न दातव्यं न दातव्यं कदाचन गुरुभक्ताय दातव्यं सच्छिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण ह्यन्यथा न च सिद्ध्यते गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते। अथ वक्ष्यामि देवेशि कवचं मन्त्रपूर्वकम् येन विज्ञातमात्रेण राजभोगफलप्रदम् ऋषिर्मे गणकः पातो शिरसि च निरन्तरम् त्राहि मां देवि गायत्री छन्दो ऋषि सदा मुखे हृदयं पातु मां नित्यमुच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकम् हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतेश्वरः परः पातु आस्यं जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षेस्तथा त्वग्रे च पृष्ठके सर्वकामश्च हृत्पातो पातु मां च करद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं तथा कट्यां द्वावुरु सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसा पादपर्यन्तम् उच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रश्च पातु माम् दिशोष्टौ च तथाकाशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च सङ्ग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः। इदं तु कवचं गुह्यं मम वक्त्राद् विनिर्गतम् त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः बाह्वमभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवी कवचं वृद्धिसिद्धिदम् एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम्। इदं रहस्यं कवचम् उच्छिष्टगणनायकम् सर्ववर्मसु देवेसि इदं कवचमनायकम्। एतत् कवचमाहात्म्यं वर्णितं नैव शक्यते। धर्मार्थकाममोक्षं च नानाफलप्रदं नृणाम्। शिवपुत्रः सदा पातु मां सुरार्चितः। गजाननः सदा पातु गणराजश्च पातु माम्। सदा शक्तिरतः पातु मां कामविह्वलः। सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः। पञ्चमोदकरः पातु मां पार्वतीसुतः। पाशाङ्कुशधरः पातु मां च धनेश्वरः। गदाधरः सदा पातु मां काममोहितः। नग्ननारीरथः पातु मां च गणेश्वरः। अक्षयं वरदः पातु शक्तियुक्ते सदा बतो। भालचन्द्रः सदा पातु नानारत्नविभूषितः। उच्छिष्टगणनाथश्च मदाघोर्णितलोचनः। नार्यो निरसास्वादः पातु मां गजकर्णकः। प्रसन्नवदनः पातु मां भगवल्लभः। जटाधरः सदा पातु मां च किरीटिकः। पद्मासनस्थितः पातु रक्तवर्णश्च पातु मां। नग्नसाममदोन्मत्तः पातु मां गणदैवतः। वामाङ्गे सुन्दरीयुक्तः पातु मां मन्मथः प्रभो। क्षेत्रपः पिशितं पातु मां श्रुतिपाठकः। भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः। स्मिताननः सदा पातु श्रीगणेशकुलान्वितः। श्रीरक्तचन्दनमय सुलक्षणगणेश्वरः। श्वेतार्कगणनाथश्च हरिद्रागणनायकः। पारभद्रगणेशश्च पातु सप्तगणेश्वरः। प्रवालगणाध्यक्षो गजदन्तो गणेश्वरः। हरबीजगणेशश्च भद्राभक्षणनायकः। दिव्यौषधिसमुद्भूतो गणेशाश्चान्तितप्रदः। लवणस्य गणाध्यक्षो मृत्तिकागणनायकः। तण्डुलागणाध्यक्षो गोमयश्च गणेश्वरः। स्फटिकाक्षगणाध्यक्षो रुद्राक्षगणदैवतः। नवरत्नगणेशश्च आदिदेवो गणेश्वरः। पञ्चाननश्चतुर्वक्त्रः षडाननगणेश्वरः। मयूरवाहनः पातु मां मूषकाशनः। पातु मां देवदेवेशः पातु मां ऋषिपूजितः। पातु मां सर्वदा देवो देवदानवपूजितः। त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभो। रङ्गस्थं च सदा पातु सागरस्थं सदावतु। भूमिस्थं च सदा पातु पातालस्थं च पातु माम्। अन्तरिक्षे सदा पातु आकाशस्थं सदावतु। चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम्। बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनम्। राजद्वारस्थितं पातु मां शीघ्रसिद्धिदः। भवानी पूजितः पातु ब्रह्म विष्णु शिवार्चितः। इदं तु कवचं देवी पठनात् सर्वसिद्धिदम्। उच्छिष्टगणनाथस्य समन्त्रं कवचं परम्। स्मरणात् भूपतित्वं च लभते साङ्गतां ध्रुवम्। वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणम्। प्रातर्मध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः। चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकम्। सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकम्। सुदारसुप्रजासौख्यं सर्वसिद्धिकरं नृणाम्। जलेऽथवा नले रण्ये सिन्धुतीरे सरित्तटे। श्मशाने दूरदेशे च रणे पर्वतगह्वरे। राजद्वारे भये घोरे निर्भयो जायते ध्रुवम्। सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे। भूतप्रेतपिशाचादि यक्षराक्षसजे भये। राक्षसी यक्षिणी क्रूरा साकिनी डाकिनी गणाः। राजमृत्युहरं देवी कवचं कामधेनुवत् अनन्तफलदं देवी सति मोक्षं च पार्वते। कवचेन विना मन्त्रं यो जपेद्गणनायकम् इह जन्मानि पापिष्ठो जपान्ते मूसको भवेत्। इति परमरहस्यं देवदेवार्चनं च कवच परमदिव्यं पार्वतीपुत्ररूपम् पठति परमभोगेश्वर्यमोक्षप्रदं च लभति सकलसौख्यं शक्तिपुत्रप्रसादात्। देव्युवाच देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक बिना ध्यानं बिना मन्त्रं बिना होमं बिना जपम् येन स्मरणमात्रेण लभ्यते चासुचिन्तितम् तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासेर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जनेरण्ये गह्वरे चरणाङ्गणे सिन्धुतीरे च गङ्गाया कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यक् जपं चरेत्। स्नानशौचादिकं नास्ति नास्ति निर्बधनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये। सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रदे निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय सखाय च वञ्चकाय वरघ्नाय ब्रह्मणि गमनाय च असक्ताय च क्रूराय गुरुद्रोहरताय च न दातव्यं न दातव्यं न दातव्यं कदाचन गुरुभक्ताय दातव्यं सच्छिष्याय विशेषतः। तेषां सिद्ध्यन्ति शीघ्रेण ह्यन्यथा न च सिद्ध्यते गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम्। देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम। एषा राजवती विद्या विना पुण्यं न लभ्यते। अथ वक्ष्यामि देवेशि कवचं मन्त्रपूर्वकम् येन विज्ञातमात्रेण राजभोगफलप्रदम्। ऋषिर्मे गणकः पातो शिरसि च निरन्तरम् त्राहि मां देवि गायत्री छन्दो ऋषि सदा मुखे हृदयं पातु मां नित्यमुच्छिष्टगणदेवता। गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः। शिखायां पातु तद्बीजं भूमध्ये तारबीजकम् हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने। पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतेश्वरः परः पातु आस्यं जिह्वां स्वयं वपुः। तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षेस्तथा त्वग्रे च पृष्ठके। सर्वकामश्च हृत्पातो पातु मां च करद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे। मायाबीजं तथा कट्यां द्वावुरु सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः। शिरसा पादपर्यन्तं मुच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रश्च पातु माम्। दिशोष्टौ च तथाकाशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः। जले नले च सङ्ग्रामे दुष्टकाराग्रहे वने। राजद्वारे घोरपथे पातु मां गणनायकः। इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतम् त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः। बाह्वमभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः। सर्वसिद्धिप्रदं देवी कवचं वृद्धिसिद्धिदम्। एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम्। इदं रहस्यं कवचं उच्छिष्टगणनायकम्। सर्ववर्मसु देवेसि इदं कवचमनायकम्। एतत् कवचमाहात्म्यं वर्णितं नैव शक्यते। धर्मार्थकाममोक्षं च नानाफलप्रदं नृणाम्। शिवपुत्रः सदा पातु मां सुरार्चितः। गजाननः सदा पातु गणराजश्च पातु माम्। सदा शक्तिरतः पातु मां कामविह्वलः। सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः। पञ्चमोदकरः पातु मां पार्वतीसुतः। पाशाङ्कुशधरः पातु मां च धनेश्वरः। गदाधरः सदा पातु मां काममोहितः। नग्ननारीरथः पातु मां च गणेश्वरः। अक्षयं वरदः पातु शक्तियुक्ते सदा बतो। भालचन्द्रः सदा पातु नानारत्नविभूषितः। उच्छिष्टगणनाथश्च मदाघोर्णितलोचनः। नार्यो निरसास्वादः पातु मां गजकर्णकः। प्रसन्नवदनः पातु मां भगवल्लभः। जटाधरः सदा पातु मां च किरीटिकः। पद्मासनास्थितः पातु रक्तवर्णश्च पातु मां। नग्नसाममदोन्मत्तः पातु मां गणदैवतः। वामाङ्गे सुन्दरीयुक्तः पातु मां मन्मथः प्रभो। क्षेत्रपः पिशितं पातु मां श्रुतिपाठकः। भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः। स्मिताननः सदा पातु श्रीगणेशकुलान्वितः। श्रीरक्तचन्दनमय सुलक्षणगणेश्वरः। श्वेतार्कगणनाथश्च हरिद्रागणनायकः। पारभद्रगणेशश्च पातु सप्तगणेश्वरः। प्रवालगणाध्यक्षो गजदन्तो गणेश्वरः। हरबीजगणेशश्च भद्राभक्षणनायकः। दिव्यौषधिसमुद्भूतो गणेशाश्चान्तितप्रदः। लवणस्य गणाध्यक्षो मृत्तिकागणनायकः। तण्डुलागणाध्यक्षो गोमयश्च गणेश्वरः। स्फटिकाक्षगणाध्यक्षो रुद्राक्षगणदैवतः। नवरत्नगणेशश्च आदिदेवो गणेश्वरः। पञ्चाननश्चतुर्वक्त्रः षडाननगणेश्वरः। मयूरवाहनः पातु मां मूषकाशनः। पातु मां देवदेवेशः पातु मां ऋषिपूजितः। पातु मां सर्वदा देवो देवदानवपूजितः। त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभो। रङ्गस्थं च सदा पातु सागरस्थं सदावतु। भूमिस्थं च सदा पातु पातालस्थं च पातु माम्। अन्तरिक्षे सदा पातु आकाशस्थं सदावतु। चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम्। बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनम्। राजद्वारस्थितं पातु मां शीघ्रसिद्धिदः। भवानी पूजितः पातु ब्रह्म विष्णु शिवार्चितः। इदं तु कवचं देवी पठनात् सर्वसिद्धिदम्। उच्छिष्टगणनाथस्य समन्त्रं कवचं परम्। स्मरणात् भूपतित्वं च लभते साङ्गतां ध्रुवम्। वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणम्। प्रातर्मध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः। चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकम्। सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकम्। सुदारसुप्रजासौख्यं सर्वसिद्धिकरं नृणाम्। जलेऽथवा नलेऽरण्ये सिन्धुतीरे सरित्तटे श्मशाने दूरदेशे च रणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवम्। सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षसजे भये राक्षसी यक्षिणी क्रूरा साकिनी डाकिनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवत् अनन्तफलदं देवी सतिमोक्षं च पार्वती। कवचेन विना मन्त्रं यो जपेद्गणनायकम् इह जन्मानि पापिष्ठो जपान्ते मूसको भवेत्। इति परमरहस्यं देवदेवार्चनं च कवच परमदिव्यं पार्वतीपुत्ररूपम् पठति परमभोगेश्वर्यमोक्षप्रदं च लभति सकलसौख्यं शक्तिपुत्रप्रसादात्।